ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राकक्षायां तत्र व्याख्यानानुरोधेन इष्टसाधन तादृशविधिस्थले सम्बन्धविशेषलाभः कथम् इष्टसाधनत्वाद्यनुमानं कथमिति दृष्ट्वा निमन्त्रणस्थले कथमनुमानं भवति इत्यपि अस्माभिः दृष्टुम्। निमन्त्रणं नाम श्राद्धनिमन्त्रणम् इत्येव न स्यात्। पूर्वमेव निमन्त्रणस्य अर्थः उक्तवान्। तादृशस्थले अनुमानं कथम् इत्येवं दृष्टमासीत्। तत्र क्वचित् अत्र सामग्री अयमत्र प्रवर्ततामित्याकारक स्वभङ्गनिमित्तक अनिष्टकर्तृच्छाविषयत्वरूप हेतुपरामर्शादिरूप इत्यस्मिन् स्थले अस्माभिः द्वेधचिन्तनं कृतमस्ति। यत्र माता वा अथवा क्रूरः क्रूरी तथा राजा अस्ति सः वा विशेषतः इदं करोति तत्र कर्तृशब्देन तादृश अनिष्ट सम्पादक पुरुषसमवेत इच्छा इत्येवं स्वीकर्तुं शक्यते। यदि अहं मातुः वचनं न शृणुयां तर्हि माता अवश्यं ताडयति इति शिशुः अनुमिनोति। अतः अनिष्टसम्पादकी अनिष्टकर्त्री अस्ति माता तत् सम्यक् एवमपि तत्र वक्तुं शक्यते। कर्तृशब्दः सम्पादकपुरुषपरः इत्यपि वक्तुं शक्यते। अनिष्टसम्पादकपुरुषपरः इत्येवं वक्तुं शक्यते, परन्तु सर्वत्र एवं न घटते इति। अतः अत्र परामर्शादि आदिशब्देन अन्यः हेतुर्वक्तव्यः। अयमत्र प्रवर्ततामित्याकारक स्वभङ्गनिमित्तक अनिष्टज्ञापक इच्छा। कर्तृशब्देन तत्काले ज्ञापकं कर्तृ इति स्थाने कर्तृशब्दस्यैव ज्ञापकत्वमित्यर्थः स्वीकर्तुं शक्यते इत्येवम् इच्छाविषयत्वमिति। यथा नियतं यत् करदानादिकमस्ति तन्न क्रियते, अन्यः कश्चन आगत्य प्रेरयति भोः अयं नियतं देयं तत् ददातु इति। तस्मिन् स्थले वृद्धस्य इच्छा अस्ति अनेन दानं कर्तव्यमिति, परन्तु तत्र अनिष्टकर्ता वृद्धः न भवति इति अत्र कर्तृशब्दः ज्ञापकपरः इत्येव उक्तम्। अपरोप्यंशः दृष्टः अयं ग्रन्थः सर्वैः नित्यकर्म वैदिकनित्यकर्मपरतया नीयते अयं ग्रन्थः, परन्तु तत् न समीचीनम् इति मया उक्तं। तन्मात्रपरत्वेन न समीचीनं, तदपि समीचीनमेव, तन्मात्रपरत्वेन न समीचीनं। किमर्थं? वेदेऽपि इति अग्रे लिखितमस्ति। नाम पूर्वम् एवं भवति, एतादृश अनुमानं भवति, इच्छाविशेषलाभश्च सुलभम् भयं सुलभं वेदेऽपि तद् अस्माभिर्वक्तुं शक्यते। तर्हि पूर्वं वेदस्य विषये तेन नैव उक्तम् इति अवश्यं ज्ञातुं शक्नुमः। अत्रापि देवदत्तः पचेदिति पूर्वं लौकिकस्थले उदाहरणं स्वीकृतं, यत्र इदानीं लौकिकस्थले एव निरूप्यमाणमस्ति, वैदिकस्थलेपि एवं वक्तुं शक्यते इति ग्रन्थकारः अग्रे वदति इति स्थितिरस्ति। अतः केवलं वेदमात्रपरत्वेन इदं नेयमिति नास्ति, लोकानुरोधेन नेतुं शक्यते। अतः एव प्रथमतः लोकानुरोधेन व्याख्यानं कृत्वा वैदिकस्थलेपि एवं व्याख्यानं कर्तव्यं। यतोहि ग्रन्थकारः अग्रे गत्वा वैदिकनित्यकर्मस्थले कथमनुमानमिति न लिखितवान्। अयमेव ग्रन्थः वैदिकपरत्वेनापि नीत्वा ग्रन्थस्य न्यूनता वारणीया भवति। तर्हि वैदिकपरत्वेन कथं व्याख्यानम् इति द्रष्टव्यम्। आहरः सन्ध्यामुपासीत अथवा यावज्जीवमपि नित्यस्थलं वा भवतु अथवा भिन्ने जुहोति स्कन्ने जुहोति इति नैमित्तिकं स्थलं वा भवतु, वैदिकस्थलेपि अस्माभिः इदम् अनुमानं स्वीकर्तुं शक्यते। तत्रापि अनिष्टसाधनीभूत अकरणप्रतियोगित्वस्य अनुमानं सामग्री एतादृशी एव वक्तव्या भवति। अयमत्र प्रवर्तताम् इति तत्र अहरः सन्ध्यामुपासीत इत्यस्मिन् स्थले आवश्यकत्वं प्रतीयते, अवश्यानुष्ठानत्वम् इत्यादि प्रतीयते। तत्फलात् अयमत्र प्रवर्तताम् इत्यस्मिन् स्थले यस्माद् वीप्सा अस्ति, वीप्साबलात् अयं पुरुषः उपनीतः सन्ध्यावन्दने प्रवर्तताम् इति न, यतोहि तत्र वीप्सा अस्ति, तस्मात् उपनीतः नियतकालिकसन्ध्यावन्दने प्रवर्तताम् इति वक्तव्यं वीप्सानुरोधेन। अथवा यावज्जीवम् अग्निहोत्रं जुहुयादिति वा यावज्जीवं दर्शपूर्णमासाभ्याम् इति वा, तत्रापि अयं पुरुषः अग्निहोत्री अथवा आहिताग्निः सः नियत कालिकदर्शपूर्णमासादु प्रवर्तताम्
इत्येवं वक्तव्यं भवति। नियतकालिक अग्निहोत्रकर्मणि प्रवर्तताम् इत्येवम् इत्याकारक स्वं यः अलौकिकः धर्मः सः तत्र विधिः व्यापारः इति उच्यते, सः अलौकिकः धर्मः। तस्य धर्मस्य भङ्गो नाम अलौकिक तत्र धर्मः यः अलौकिकः तस्य आकारोऽपि स्वीकृतः। तर्हि तस्य विषयीभूत अलौकिकधर्मस्य शाब्दभावनायाः विषयीभूतः यः अंशः तस्य असिद्धिरेव, नाम अकरणमित्येव भवति। तादृशः यः भङ्गः, तादृशभङ्गनिमित्तकं यदनिष्टं किमर्थम् आवश्यकत्वं इच्छा नाम अलौकिकधर्मे विषयः आवश्यकत्वं विषयः आसीत्, अवश्यानुष्ठेय। यतोहि निमित्त बलाद्वा नैमित्तिक वीप्सा बलाद्वा तत्र अवश्य सम्पादनीयमिति तत्र आवश्यकत्वम् अत्र इति कर्मणि विशेषणत्वेन तत्र प्रविष्टमस्ति। उपनीतः पुरुषः नियतकालिक नियतत्वं वा आवश्यकत्वं वा इत्यादि तत्र प्रविष्टं भवति। तद्बलादेव तद्भङ्गे सति नियतकालिकं यदि न क्रियते तर्हि अवश्यानुष्ठेयत्वमस्ति। आवश्यकत्वं च किं रूपं नानुष्ठीयते चेत् दोषो भवति इत्युन्नीयते। अतः तादृशभङ्गनिमित्तकं यदनिष्टं शाब्दभावनायाः यः भङ्गः प्रवृत्त्यभावः अकरणमित्यादि तन्निमित्तकं यदनिष्टम् आवश्यकत्वम् उक्तमस्ति, आवश्यकत्वम् अस्माभिर्न सम्पादितं चेत् अनिष्टं किञ्चित् जायते इत्युन्नीयते। तादृश ज्ञापिका इयमिच्छा अस्ति। इच्छा इति पदेन अत्र अलौकिकः व्यापारो ग्राह्यः। मया पूर्वमेव उक्तम्, अयं ग्रन्थः लोकानुरोधेनैव लिखितः अस्ति। यतोहि अग्रे गत्वा वेदेऽपि इति उच्यते। इदं मया असकृदुक्तं, द्वित्रिवारम् इदानीम् उक्तम्। अतः अत्र इच्छाशब्दः कथं लिखितः? ग्रन्थकर्तुः मनसि इदं स्थलं लौकिकस्थलाभिप्रायेणैव वर्तते। वैदिकस्थले नित्ये नैमित्तिके कर्मणि विशेषतः हेत्वन्तरं नोक्तमस्ति इति कृत्वा इदमेव अस्माभिः स्वीक्रियते अनायत्या इति स्थितिः। अस्मादत्र इच्छा इति कथं ग्रन्थकारः लिखति, कर्तृ इति शब्दं कथं लिखति इत्यादि न शङ्क्यम्। सर्वस्यापि स्वारस्यम् उक्तमेव। कर्तृ इति यथा माता वा अथवा क्रूरः राजा यत्र वर्तते तत्र सम्यक् घटते। आदिशब्दोऽप्यस्ति। आदिशब्देन अन्यदपि अस्माभिः लिङ्गमुन्नेयम्। किम्? अनिष्टज्ञापक इच्छाविषयत्वं यत्र वृद्धः वदति, अथवा वैदिकस्थले तावत् तादृश अनिष्ट ज्ञापक शाब्दभावना विषयीभूत कृतविषयत्वम् इत्येवमपि वक्तुं शक्यते। आदिशब्दः अस्ति, सर्वस्यापि सङ्ग्रहः भविष्यति। सर्वस्यापि कर्तृपदेनैव लम्बनमिति नास्ति। एतं सर्वं मनसि निधेयम्। अत्र इच्छा वेदे न घटते इति चेत् सर्वमपि उत्तरम् उक्तमस्ति। अतः तादृश स्वभङ्ग निमित्तं यदनिष्टम्, यतोहि आवश्यकत्वं विषये प्रविष्टम्, नियतकर्मणि प्रवर्तताम्, आवश्यकं यत् कर्म तत्र प्रवर्तताम् इत्येवम्। अतः तस्य यदि भङ्गः जातः तर्हि अनिष्टं किञ्चित् स्यात्। आवश्यकत्वं न रक्षितं किल, नियतत्वं न रक्षितं किल इति लोकानुभवसिद्धमस्ति। अवश्यं यद् देयं तन्न दीयते चेत् दण्डादिकं भवति। करदानादिकम् अवश्यं कर्तव्यं, न क्रियते चेत् दण्डादिकं किञ्चित् भवति इति लोके अनुभवारूढमस्ति। अतः तदनुरोधेन उन्नीयते, अनिष्टमुन्नीयते। तादृश अनिष्ट ज्ञापिका इच्छा शब्दभावना तद्विषयीभूतप्रवृत्तिविषयत्वं को अस्ति इति चेत् सन्ध्यावन्दनादौ अस्ति। तर्हि एवम् अनुमानं भवति, सन्ध्यावन्दनम् अनिष्टसाधनीभूत अकरणप्रतियोगी उपनीतः नियतकालिकसन्ध्यावन्दने प्रवर्तताम्, अवश्यकर्तव्य नियतकालिकसन्ध्यावन्दने प्रवर्तताम् इत्याकारक स्वभङ्गनिमित्तक अनिष्टज्ञापक शाब्दभावनाविषय प्रवृत्तिविषयत्वात् इत्येवं हेतुर्भवति। अत्र कर्तृशब्दः मया निष्कासितः, यतोहि तत्र कर्तृशब्दस्य ज्ञापकमित्यर्थः स्वीकृत्य अत्र आदिशब्देन हेत्वन्तरं मया उच्यते। कर्तृशब्दघटितः हेतुरन्यः, कर्तृशब्दस्थाने ज्ञापकत्वं निवेश्य हेतुरन्यो भवति इत्येवम्। अतः अत्र ज्ञापकत्वम् इत्येवम्। यतोहि तत्र तादृश अनिष्टसम्पादकः शब्दः इति न भवति किल। अत्र इच्छा आश्रयेण तादृश इच्छाशब्देन अत्र शब्दभावना ग्राह्य। तदाश्रयः अस्ति शब्दः। शब्दः अनिष्टं करोति इति नास्ति। अहरः सन्ध्याम् उपासयति इति शब्दः अनिष्टं सम्पादयति वा? न,
शब्दः न सम्पाद्यते इति कृत्वा अत्र ज्ञापक शब्दभावना विषयीभूत प्रवृत्तिविषयत्वम् इत्येवं वक्तव्यं भवति। अत्र पुनः तत्र अनिष्टविषयिणी इच्छा इत्यपि उच्यते कैश्चित्। अनिष्टविषयिणी इच्छा नाम एवं भवति, अयमत्र अवश्यकर्तव्ये कर्मणि प्रवर्तताम् अन्यथा तस्य अनिष्टं भवतु इति काचन इच्छा, परन्तु एवं न स्वीकर्तुं शक्यते। अनिष्टं भवतु इति इच्छा तत्र कथं भवद्भिः इच्छायां सह विषयः स्वीक्रियते। इच्छा नाम का? लिङ्गबोध्यः अर्थः। सम्यक् लिङ्गबोध्यस्य अर्थस्य अयम् इति विषयः वक्तुं शक्यते, यतोहि तत्र आख्यातेन कर्ता लक्ष्यते। कदाचित् देवदत्तः पचेत् इत्यादौ अयं पदार्थः तत्र शाब्दबोधे भासते इति इच्छायां सह विषये इति वक्तुं शक्यते। अत्र नियमेन धात्वर्थः उपस्थितो भवति। धात्वर्थः अत्र इति पदेन स्वीक्रियते। सामान्यतः दध्ना जुहोति इत्यादौ उपपदार्थोऽपि स्वीक्रियते। सामान्यतः धात्वर्थः। प्रवर्ततां प्रवृत्तिः आख्यातेन लभ्यते। तत्र वीप्सानुरोधेन कदाचित् नियतं कर्म इत्यपि अस्माभिर्वक्तुं शक्यते, अवश्यं कर्म इत्यपि वक्तुं शक्यते। तावतापि अनिष्टम् इति को शाब्दबोधे भासते? अनिष्टस्य शाब्दबोधे भानमेव नास्ति। शाब्दबोधे भानं नास्ति चेत् तस्याम् इच्छायाम् अनिष्टं विषयः इति भवता कथम् उन्नीयते? तत् पूर्वं प्रक्रिया काचन दर्शिता अस्ति। का प्रक्रिया? इच्छारूपत्वम् अवधारितम्। पाकविषयकृतिसम्बन्धात् पाकेयं प्रवर्ततामित्याकारकत्वं सिद्धम्। शाब्दबोधे यः विषयः भासते तदनुरोधेन आकारः अस्माभिरुन्नीयते। सम्यगस्ति। शाब्दबोधे अनिष्टं नैव भासते। शाब्दबोधे को अनिष्टं भासते? अहरः सन्ध्यामुपासीते इत्यत्र अनिष्टं भासते वा? न भासते। अनिष्टस्य भानमेव नास्ति। वीप्सानुरोधेन नियतत्वं भासते, कदाचित् निमित्तानुरोधेन आवश्यकत्वं वा भासेत। तावतापि अनिष्टम् इत्यादीनां भानं नास्ति। अनिष्टादीनां यदि शाब्दबोधे भानमेव नास्ति, भवता कथम् अनिष्टविषयिणीम् इच्छति आकारे अनिष्टस्य प्रयोजनं स्वीक्रियते, आकारे अनिष्टस्य प्रवेशः स्वीक्रियते। यद्यपि तत्र आप्तः आप्तसमवेतत्वं प्रमाणान्तरेण ज्ञातं, तद्वदत्रापि इच्छायां शाब्दबोधे यः विषयः स एव विषयः इति नास्ति। यथा आप्तनिष्ठत्वं प्रमाणान्तरेण ज्ञातं, तुल्यवित्तवेद्यता, अनन्तरं वचनेङ्गितादिना इत्यादि आनीतं, तद्वद् अस्माभिरपि प्रमाणान्तरेण अत्र इच्छायाम् अनिष्टं विषयः इत्युन्नीयते इति वक्तुं शक्यते। कथं? शाब्दबोधे विषयः अपेक्षते इति नास्ति। यथा पूर्वम् आप्तनिष्ठत्वम् इति इदं कथं लब्धं? प्रमाणान्तरेणैव इति लिखितं कण्ठतः। प्रमाणान्तरेण समानसंवित्संवेद्यतर आप्तनिष्ठ इच्छा इति यथा स्वीक्रियते, तद्वद् अनिष्टमपि अस्माभिः प्रमाणान्तरेण उन्नीय अस्याम् इच्छायां विषयः इति स्वीक्रियते इति भवति। तथापि अपेक्षा नास्ति। किमर्थम्? अनिष्टम् उन्नीयते सत्यं, तस्याम् इच्छायां सः विषयः इति न। इच्छा कीदृशी? भवता वैदिकस्थले मया उच्यते, लोके वृद्धस्य स्यादपि एवं। भवान् नियतं देयं यत् करादिकं तद् ददातु, अन्यथा राजा किं कुर्यात्? अनिष्टं किञ्चित् सम्पादयेत् इत्येवं सः वक्तुं प्रभवति। परन्तु वैदिकस्थले अनिष्टम् उन्नीयते, तत् तस्याम् इच्छायां विषयः इति न भवति, उन्नीयते अस्माभिः। यथा तत्र या अर्थापत्त्या उन्नीयमानमपूर्वं तादृशशाब्दबोधे विषयः इति स्वीक्रियते एव। अयं पुरुषः स्वर्गसम्पादनार्थम् अपूर्वद्वारा यागे प्रवर्तताम् इति भवति वा? नोच्यते। तथा अस्माभिर्नोच्यते। अपूर्वं प्रवेश्य इच्छायाः आकारः नोच्यते। स्वर्गसम्पादनार्थं यागे प्रवर्तताम् इति शाब्दभावनायाः आकारः। अयं पुरुषः स्वर्गसम्पादनार्थम्, अयं नाम तादृश अधिकारविशेषणविशिष्टः पुरुषः स्वर्गसम्पादनार्थम् अस्मिन् यागे प्रवर्तताम् इत्येव। तत्र अग्रे उन्नीयमानम् अपूर्वमपि तस्यां शाब्दभावनायां विषयः इत्यादि कल्प्यते वा? अस्माभिर्न कल्प्यते किल? तर्हि अत्र किमर्थम् अनिष्टं शाब्दभावनायां विषयः इति स्वीकार्यम्? अपेक्षा नास्ति। एतादृश आवश्यकत्वान्यथानुपपत्य निमित्तबलाद् आवश्यकत्वं ज्ञातं, वीप्सबलात् कदाचित् नियतत्वं ज्ञातं, तद्बलात् न क्रियते, अवश्यं कर्तव्यं। फलादिकं न अनुसन्धे, फलाद्यनुसन्धाने इति न, अवश्यं भवता कर्तव्यम् इत्येव।
तर्हि न प्रवृत्तिसम्पादनं तर्हि कथं स्यात्, न क्रियते चेत् भवति किञ्चित् अनिष्टम् इत्येवम् उन्नीयते। आवश्यकत्वान्यथानुपपत्य उन्नीयते। यथा क्षणिकस्य यागस्य कालान्तरभाविस्वर्गजनकत्वान्यथानुपपत्य अर्थापत्य अपूर्वम् उन्नीयते, स च शाब्दभावनायां न विषयः। तद्वत् विषयः भवति चेदपि अग्रे विध्यन्तरं वाक्यान्तरं प्रकल्प्यत्येव वार्तिककृद्भिरुच्यते। अपूर्वं कृत्वा इति वाक्यान्तरं प्रकल्प्य अपूर्वस्य शाब्दत्वं सम्पाद्यते, वाक्यान्तरं प्रकल्प्यैव। अस्मिन् विधौ सः विषयः इति केनापि नोच्यते। तद्वत् अत्रापि अवश्यकर्तव्यं अवश्यकर्तव्यीभूते कर्मणि किञ्चित् फलसाधनं तन्न ज्ञातं तर्हि प्रवृत्तिः कथम् इति चेत् इत्यादि जिज्ञासाय तर्हि आवश्यकत्वबलादेव तर्हि न क्रियते चेत् किञ्चित् अनिष्टं स्यादित्यर्थापत्य उन्नीयते। उन्नीयमानस्य तादृशशाब्दभावनायां विषयत्वम् अपेक्षते इति निर्बन्धो नास्ति इति मनसि निधेयम्। अतः तादृश अयं विषयः इदानीं हेतुः अस्माभिः दृष्टः। वैदिककर्मकरत्वेनापि अयं हेतुः अस्माभिः स्वीकर्तुं शक्यते। कर्तृशब्दस्य तत्काले किं ग्राह्यं, ज्ञापकत्वमित्यर्थः ग्राह्यः। कर्तृशब्दस्थाने ज्ञापकम् इति निवेश्य हेतुर्वक्तुं शक्यते। इच्छास्थाने तत्र अस्मिन् इदानीं शब्दभावना अलौकिकः धर्मः इत्येवं रीत्या वक्तुं शक्यते। स्पष्टमस्ति। वैदिकस्थलेपि स्वीकर्तुं शक्यते, परन्तु वस्तुतः ग्रन्थकारः लौकिकस्थलमभिप्रेत्यैव लिखितवेतुः अग्रिवेदेऽपि इत्यस्ति। अतः इच्छा कर्तृशब्दः स्वरसतः अत्र उपपद्यते। अस्तु, स्वपदम् इच्छापरं दृष्टमस्ति अस्माभिः। इदञ्च तत्र तत्र कौस्तुभादौ स्पष्टम्। क्व क्व किं किम् अनुमीयते इत्येवं क्वचित् इष्टसाधनत्वानुमानं, क्वचिच्च अनिष्टसाधनीभूत अकरणप्रतियोगित्वानुमानं, क्वचित् अनिष्टसाधनत्वानुमानम् इत्येवं, अथवा क्वचित् एतत् फलाधिक्यसम्पादकानुमानं, षोडशिग्रहणं फलाधिक्यसम्पादनानुकूल उपकार अतिरात्रोपकारजनकम् इत्येवं रीत्या इष्टसाधनत्वमेव, परन्तु तत्र इतोपि फले उत्कृष्टता इत्यादिपि अंशः तत्र भासते। तादृशानुमानं कदाचित् पूर्वम् अभ्युनुज्ञाविधिस्थले अस्माभिः दृष्टम् अनिष्टसाधनत्वा भावः अनुमीयते इत्येवम् अनेकथा तत्र अनुमानं भवति। आदिशब्देन इदं सर्वं तत्र अन्यदपि अनुमातुं शक्यते इत्येवम्। अतः अयम् अंशः तत्र तत्र कौस्तुभादौ स्पष्टतयैव उल्लिखितः अस्ति। तस्याश्च प्रवृत्तिप्रयोजकत्वं स्पष्टमेव इति संसर्गस्य तत्त्वेन लाभः। तस्याश्च इच्छा, इयं या इच्छा अस्ति, तस्याः इच्छायाः प्रवृत्तिप्रयोजकत्वं स्पष्टमेव एतादृश अनुमानद्वारा। अनिष्टसाधनीभूत अकरणप्रतियोगित्वम् इति यदि अनुमीयते, यस्य पुरुषस्य अनिष्टे बलवान् द्वेषः अस्ति, उत्कटद्वेषः अस्ति, तर्हि तादृश उत्कटद्वेषावस्था कालिकद्वेष अवस्थायाम् अनिष्टसाधनीभूत अकरणप्रतियोगित्वानुमानं यदि भवति, तर्हि तत्र अवश्यं तस्मिन् कर्मणि प्रवृत्तिर्वक्तुं शक्यते इत्येवम् अभिप्रायः। अतः प्रवृत्तिप्रयोजकत्वं सम्पादयितुं शक्यते स्पष्टमेव इति संसर्गस्य तत्त्वेन लाभः। संसर्गः कीदृशः? ज्ञानविशेषजन्य परामर्शादिज्ञानं वक्तव्यं किल अस्माभिः। ज्ञानविशेषजन्य अनुमितिप्रयोज्यत्वम् इति यः संसर्गः, तत्र अनुमितिः अपि या काचन अनुमितिः स्यात्। इष्टसाधनत्वानुमितिः, अनिष्टसाधनीभूताकरणप्रतियोगित्वानुमितिः, कदाचित् फलाधिक्यसम्पादक उपकारजनकत्वानुमितिः, कदाचित् अनिष्टसाधनत्वा भावाद्यनुमितिः, निषेधस्थले अनिष्टसाधन इत्येवं रीत्या तत्र तत्र अनुमानं भिद्यते, अनुमितिर्भिद्यते। परन्तु सर्वस्याऽप्यनुमितेः प्रवृत्ति तादृश अनुमितिप्रयोज्यत्वं प्रवृत्तौ अस्ति। स्पष्टमेवेति संसर्गस्य तत्त्वेन लाभः। इच्छाविशेषलाभश्च इत्युभयं सुलभम्। यथा संसर्गविशेषो लभ्यते तद्वत् व्यापारविशेषः इच्छारूपः। सा च पुनः इच्छा या काचन इच्छा न, अपि तु आकारविशेष विशिष्ट इच्छा लभ्यते। अयमत्र प्रवर्ततामित्येवं रूपेण इच्छाविशेषोऽपि लभ्यते। व्यापारः इच्छारूपः इति विशेषलाभः, इच्छायामपि कश्चन विशेषः एतादृश आकारिक इच्छा इति इच्छाविशेषलाभश्च इत्युभयं सुलभम्। संसर्गोऽपि स्पष्टतया अवगम्यते,
तादृशव्यापारः इच्छाविशेषः इत्यपि स्पष्टतया अवगम्यते इत्येवम् अत्र निमन्त्रणस्थले कथम् अनुमानं भवति, अनुमानप्रक्रिया कथं भवति इत्यस्माभिर्दृष्टम्। तदत्र व्याख्यानम्। ननु नित्यकर्मस्थले अनुपपत्तिः तत्र इच्छायाः इष्टसाधनत्वानुमापकत्वयोगात् इत्यतः क्वचिदिति नित्यकर्मस्थले इत्यर्थः। पूर्वं सर्वत्र तथैत्यादिदेवतं सामान्यतः इष्टसाधनत्वादिकं नित्यकर्मस्थले तथा वक्तुं न शक्यते। इष्टसाधनत्वानुमापकत्वं न सम्भवति इति पूर्वोक्त अनुमानं तत्र न घटते किल इति जिज्ञासायां क्वचिदित्यर्थः। इष्टसाधनत्व अनुमापकत्व अयोगादित्यस्य विशेषतः फलसाधन फलकामः इत्यादि किञ्चित् स्वर्गकामः इत्यादि न श्रूयते। एवञ्च विशेषतः वीप्सा इत्यादि किञ्चित् भवति इत्येतत् अभिप्रायेण इष्टसाधनत्व अनुमापकत्व अयोगः सकृत् क्रियते चेत् लभ्यते इति किञ्चित् उच्यते चेत् जनाः प्रवर्तन्ते। प्रतिदिनं कर्तव्यम् इति उच्यते ईषद् बन्धनवत् प्रतिदिनं कर्तव्यम् इत्येव बन्धनवत् भवति। अतः तत्र झटिति इष्टसाधनत्वम् अवगन्तुं न शक्यते पुरुषाणां तथा। अतः तत्र उच्यते अनिष्टसाधनीभूत अकरणप्रतियोगित्वादेः अनुमाने अनिष्टेति। अत्र च प्रतियोगित्वं सम्बन्धविशेषः यस्मिन् असति अस्य अकरणम् इति प्रतीतिः उपजायते। प्रतियोगित्वं नाम सम्बन्धविशेषः इति भवतु। किमर्थं तथा इति चेत् तादृश किमर्थं तथा इत्यग्रे उच्यते। सम्बन्धविशेषः कीदृशः इति चेत् यस्मिन् असति अस्य अकरणमिति प्रतीतिरुपजायते। यादृशसम्बन्धस्य अभावे अस्य अकरणम् अस्य अनुष्ठानं न जातम् अस्य अनुष्ठानमस्ति इत्येवं प्रतीतिरुपजायते। तादृशसम्बन्धः एव प्रतियोगित्वमिति भवति। सम्बन्धविशेषः नाम यादृशसम्बन्धाभावे अस्य अनुष्ठानमिति प्रतीतिर्जायते तादृशसम्बन्धः एव अत्र प्रतियोगित्वशब्देन विवक्षितः। न तु अभावप्रतिस्पर्धे स्वरूपसम्बन्धः। सामान्यतः नैयायिकादिषु यथा उच्यते प्रतियोगिभावः इत्यादि अभावनिरूपितप्रतियोगिता घटाभावो नाम इति न घटाभावस्थले घटाभावात्मक अभावनिरूपिताया प्रतियोगिता घटनिष्ठा सः अभावप्रतिस्पर्धिरूपः वर्तते। तादृश साजया अभावप्रतिस्पर्धिरूपा प्रतियोगिता सा स्वरूपसम्बन्धविशेषा इत्यङ्गीक्रियते। प्रतियोगिता नाम प्रतियोगिस्वरूपः इति भवति सामान्यतः। एवम् अङ्गीकरणमत्र नेष्यते। किमर्थं तस्य करणे एव सत्त्वेन सन्ध्यावन्दनज्योतिष्ठोमः असम्भवात्। अकरणप्रतियोगित्वं नाम एतत् करणे एव सत्त्वेन इत्यस्य स्वरूपसम्बन्धविशेषरूप उच्यते प्रतियोगिता स्वरूपसम्बन्धरूपविशेषप्रतियोगिता इति स्वीक्रियते। सः प्रतियोगिस्वरूपो भवति। प्रतियोगिस्वरूपः इति यदि भवति तर्हि प्रतियोगिनः अनुष्ठानं भवति चेदेव किम् आयाति एतत् वक्तुं शक्यते। प्रतियोगिता इति वक्तुं शक्यते। प्रतियोगिनः अनुष्ठानमेव यदि न कृतं प्रतियोगिनः अनुष्ठानमेव यदि नास्ति तर्हि तत्र स्वरूपमेव न निष्पन्नम् अस्ति इति कृत्वा स्वरूपसम्बन्धरूपप्रतियोगिता अपि तत्र वक्तुं न शक्यते इत्येव नाम अभिप्रायः एवमस्ति। ज्योतिष्टोमः अथवा अग्निहोत्रादिकं सन्ध्यावन्दनादिकं नैव अनुष्ठितं तर्हि तत्र
सन्ध्यावन्दने प्रतियोगिता वक्तुं न शक्यते। किमर्थम्? सन्ध्यावन्दनं यदि नानुष्ठितं तर्हि सन्ध्यावन्दनरूपप्रतियोगी न निष्पन्नः। प्रतियोगी एव न निष्पन्नश्चेत् प्रतियोगिस्वरूपा या प्रतियोगिता सा वक्तुमेव न शक्यते। प्रतियोगिता प्रतियोगिस्वरूपा अस्ति। तर्हि अस्माभिरत्र सन्ध्यावन्दनं पक्षीकृत्य अनिष्टसाधनीभूत अकरणप्रतियोगी प्रतियोगिनी सन्ध्या अस्तु सन्ध्यावन्दनम् अनिष्टसाधनीभूत अकरणप्रतियोगी इति वक्तव्यम्। सन्ध्यावन्दनं नैव अनुष्ठितं चेत् तत्र अकरणप्रतियोगित्वं कथमायाति? अनुष्ठाने सत्येव तस्य सद्भावे एव करणे एव नाम सद्भावे एव किं वक्तुं शक्यते? प्रतियोगित्वं वक्तुं शक्यते। यतोहि प्रतियोगित्वमिति कीदृशस्वरूपं? प्रतियोगिस्वरूपमस्ति। प्रतियोगिनः अत्र एतत् नास्ति, अनुष्ठानं नास्ति, स्वरूपमेव नास्ति इति कृत्वा स्वरूपसम्बन्धरूपप्रतियोगिता अपि वक्तुं न शक्यते। प्रतियोगिता प्रतियोगी अनयोः ईषदभेदः। तस्मात् सन्ध्यावन्दनमेव नास्ति चेत् तदभिन्न या स्वरूपसम्बन्धात्मिका प्रतियोगिता सापि वक्तुं न शक्यते इत्येकम्। अथवा एवमपि व्याख्यानं कर्तुं शक्यते। तस्य करणे एव कस्य अभावः उच्यते इति चेत् आकारणस्य प्रतियोगित्वमिति। आकरणं करणं नाम अनुष्ठानम्, अननुष्ठानम्, अकरणं नाम अननुष्ठानम्। अननुष्ठानस्य प्रतियोगित्वं को अस्ति? अनुष्ठाने एव अस्ति, करणे एव अस्ति। करणं नाम अनुष्ठानम् इत्येव। यागः अन्यः, यागस्य अनुष्ठानम् अन्यते। तत्र षष्ठीव निर्देशः दृश्यते। यागस्य अनुष्ठानम् इत्येव दृश्यते। तस्मात् यागस्य करणं, यागस्य यत् करणं तादृशकरणे प्रतियोगिता अस्ति, यागे प्रतियोगिता उक्ता भवति वा? न भवति। अस्माभिः यागः पक्षीकृतः अस्ति। यागः नाम ज्योतिष्टोमयागः अनिष्टसाधनीभूत अकरणप्रतियोगी इत्युच्यते। अयि भोः, अकरणप्रतियोगित्वं करणे अस्ति, अनुष्ठानाभावप्रतियोगित्वम् अनुष्ठाने अस्ति। यागे अस्ति वा अत्र बाधः स्यात् किल इति शङ्का स्यात्। अतः अत्र उच्यते यस्मिन् असति अस्य अकरणमिति प्रतीतिरुपजायते सः सम्बन्धः। यादृशसम्बन्धाभावे यागस्य सन्ध्यावन्दनस्य होमस्य वा अकरणमिति प्रतीतिरुपजायते तादृशसम्बन्धः अत्र प्रतियोगित्वमित्युच्यते। तत्र इदानीं तादृशसम्बन्धविशेषः इत्यनेन सः सम्बन्धः यागेऽपि नेतुं शक्यते। सम्बन्धविशेषः इत्युक्तं किल, यागेऽपि नेतुं शक्यते। इदानीं प्रतियोगित्वम् इत्युक्तं चेत् अकरणस्य प्रतियोगित्वं करणे एव भवति इति कृत्वा यागे नेतुं न शक्यते इति बाधः स्यात् इत्यपि व्याख्यानं सम्भवति। तस्य करणे एव सत्त्वेन इत्यस्य कः अर्थः इति चेत् अकरणस्य प्रतियोगित्वं करणे भवति इत्येवम्। यागे कथं भवति? यागः करणम् अनयोर्मध्ये भेदः अस्ति। यागस्य करणं, करणं नाम करणकारकमिति न, यागः करणकारकमस्ति तन्न। अकरणं नाम अननुष्ठानमित्यर्थः। अननुष्ठानस्य प्रतियोगित्वं अनुष्ठाने अस्ति। अनुष्ठानमन्यत् यागः अन्यः, यागस्य अनुष्ठानमित्युच्यते। तस्मात् भेदः अस्ति इति। प्रत्यवायरूप अनिष्टसाधनीभूतं यद् अकरणम् अनुष्ठानं तत् प्रतियोगित्वस्य इत्यर्थः। आहत्य अनिष्ट इत्यस्य कः अर्थः इति चेत् अनिष्टं नाम प्रत्यवायः। प्रत्यवायरूपं यदनिष्टं तत् साधनीभूतं यदकरणम् अननुष्ठानं तत् प्रतियोगित्वस्य इत्यर्थः। प्रतियोगित्वादेरपि तस्याप्यनुमितिः। यथा उपनीतस्य सन्ध्यावन्दने प्रवर्तनम् को इदं भवति इति निरूप्यते। प्रतियोगित्वादेरपि अनुमितिर्भवति इति अध्याहारः कर्तव्यः। क्वचिच्च अनिष्टसाधनीभूत अग्रणप्रतियोगित्वादेरपि अनुमितिर्भवति इति। अत्र दृष्टान्तः उच्यते यथा उपनीतस्य सन्ध्यावन्दने प्रवर्तनम् अस्ति। कथम्? अनिष्टसाधनीभूतं यदकरणं सन्ध्यावन्दन अकरणं तत् प्रतियोगित्वं सन्ध्यावन्दने अस्ति। सन्ध्यावन्दनं यदि न क्रियते तर्हि किं स्यात्? प्रत्यवायः स्यादित्येवम्। तद् अनुमापिकाया प्रवर्तकेच्छा कीदृशी? सन्ध्यावन्दने अयं प्रवर्तताम् इत्याकारिक इच्छा।
तादृश इच्छा वर्तते इति सन्ध्यावन्दने अयं प्रथमेत्याकारिक इच्छा अस्ति। इदानीम् अकरणे प्रत्यवायः कथम् अवगम्यते इति चेदुच्यते तदकरणे श्रुतिस्मृत्योः प्रत्यवायः अवगमात्। श्रुतिस्मृतिभ्याम् श्रुत्यापि स्मृत्यापि श्रुतौ स्मृतौ च इत्येवं प्रत्यवायः अवगम्यते। अकरणे तथा निरूपणमस्ति। प्रायश्चित्तादिविधानमस्ति। प्रायश्चित्तान्यथानुपपत्ते अस्माभिः किम् उन्नेतुं शक्यते? अकरणे प्रत्यवायः अस्ति तुन्नेतुं शक्यते। तदकरणस्य अनिष्टजनकीभूतत्वं ज्ञाप्यते। श्रुतिस्मृत्योः प्रत्यवाय अवगमः यस्मादस्ति तस्मादकरणस्य अनिष्टजानकीभूतत्वं ज्ञाप्यते तेन। तथा च अयमत्र अनुमानप्रयोगः कथं भवति? सन्ध्यावन्दनम् अनिष्टजनकीभूत अकरणप्रतियोगी अयमत्र प्रवर्ततामित्याकारक स्वीय इच्छाभङ्गनिमित्तक अनिष्टकर्तृप्रवर्तक इच्छाविषयत्वात् इति। सन्ध्यावन्दनं पक्षीकृत्य अनिष्टजनकीभूत अकरणप्रतियोगित्वं साध्यते। हेतुः अयमत्र अत्र उक्तः एव हेतुः अयमत्र प्रवर्तताम् उपनीत अयं नाम उपनीतः अत्र नाम नियते सन्ध्यावन्दने अहरः सन्ध्या इत्यस्ति वाक्ये अतः अहरः इत्यनेन वीप्सया नियतत्वम् अवगम्यते। तादृश अवश्यकर्तव्य अथवा नियतसन्ध्यावन्दने प्रवर्तताम् इत्याकारक स्वीय इच्छाभङ्गनिमित्तक अनिष्टकर्तृप्रवर्तकेच्छा विषयत्वात् इत्येवम् अत्र अनुमानं भवति। अयमत्र प्रवर्तताम् इत्यत्र अयं नाम कः? उपनीतः अधिकारी दृष्टमस्माभिः। अत्र नित्यकर्मणि नाम नियतं यत् अहरः इत्यादि वीप्सानुरोधेन नित्यं कर्म इत्यवगम्यते। प्रवर्ततामित्याकारिकाया स्वकीय इच्छा प्रवर्तकेच्छा स्वं नाम इच्छा तद्भङ्गनिमित्तकं यदनिष्टं तादृशभङ्गः नाम विषय असिद्धिः अस्माभिः दृष्टं यदनिष्टं तादृश अनिष्टकर्ता यः प्रवर्तकः तदिच्छाविषयत्वादित्यर्थः। अत्र सामान्यतः इदानीम् उच्यते अग्रे गत्वा एवं सम्यक् नास्ति इत्यपि उच्यते। तादृश अनिष्टकर्ता इति तु राजादिस्थले वक्तुं शक्यते। अनिष्टस्य कर्ता राजा अथवा अनिष्टस्य कर्त्री माता ईषद् मात्र किञ्चित् कार्यमुक्तम् अथवा सामान्यतः तन्न श्रुतं चेत् स ईषद् भर्सनं करोति ताडनं करोति शिशोः कृते इत्येवम् अनिष्टस्य कर्त्री माता इत्येवं वक्तुं शक्यते। आचार्यः इति पठन्तु इत्युक्तं न पठन्ति चेत् भर्सनं कुर्वन्ति अनिष्टं किञ्चित् जनयन्ति इत्येवं वक्तुं शक्यते। परन्तु वैदिकस्थले न भवति इति अस्माभिः दृष्टमेव अस्ति। अयमंशं दृष्टः एव अस्ति। अस्तु तादृश अनिष्टकर्ता यः प्रवर्तकः तदिच्छाविषयत्वादित्यर्थः। अत्र सन्ध्यावन्दन अकरणे प्रवर्तकस्य स्वीयेच्छा भङ्गो भवति। तद्भङ्गेन उपनीतस्य अनिष्टं जायते। तद्वारा प्रवर्तकः उपनीतस्य अनिष्टकर्ता भवति इत्याधुनिकाः केचित् विद्वांसः व्याकुर्वते। कथं प्रवर्तकः अनिष्टकर्ता भवति इत्येवम् उच्यते। सन्ध्यावन्दनं यदि न क्रियते तर्हि प्रवर्तकस्य स्वकीय इच्छा तस्याः भङ्गः जातः। स्वकीय इच्छा का? अयमत्र प्रवर्ततामिति इच्छा तस्याः भङ्गः जातः। तादृशभङ्गेन उपनीतस्य अनिष्टं जायते। माणवकस्य अनिष्टं जायते। तद्वारा प्रवर्तकस्यापि प्रवर्तकः उपनीतस्य अनिष्टकर्ता भवति। यस्मात् प्रवर्तकस्य इच्छायाः भङ्गानुरोधेन अस्य अनिष्टं जातं तस्मात् प्रवर्तकः अनिष्टकर्ता इति एवं वक्तुं शक्यते इति केचित् आधुनिकाः विद्वांसः एवं व्याख्यानं कुर्वन्ति इत्येवम्। तत्र एवं चिन्तयितुं प्रभवामः। नचिकेताः यमस्य यमगृहस्य द्वारे प्रायः रात्रित्रयं तत्रैव स्थितवान् इति कठोपनिषदि तथा श्रूयते। तस्य सत्कारः न कृतः इत्येवं चिन्तयामः। तस्य ईषत् इच्छायाः भङ्गो जातः झटिति। एवम् इदानीम् अहं काञ्चन कथां मदीयां कथामेव वदामि। अहं
ईषत् तत्र अन्यथा नयामि, यथा मम अपेक्षते तथा नयामि। वस्तुतः कथा अन्यादृशी अस्ति। सः इदानीं कश्चित् आगतः, एवं चिन्त्यताम्, कश्चित् आगतः अस्ति, ब्राह्मणः राज्ञः समीपे आगतवान्। सः तत्र राजगृहात् बहिः स्थितः। तस्य मनसि कथमस्ति इति चेत्, झटिति इदानीं दिनत्रयादनन्तरं पुत्र्याः विवाहः अस्ति, ईषत् धनं लभ्यते चेत् अहं समीचीनतया पुत्र्याः विवाहं कर्तुं प्रभवामि इत्येवं राज्ञः गृहसमीपे गच्छति। तत्र गत्वा पश्यति, परन्तु तत्र राजगृहे नासीत्, अन्यत्र क्वचित् गतवान् अस्ति। सः तत्र दिनत्रयं तत्रैव तिष्ठति। परन्तु इदानीं यस्मिन् दिने विवाहः अस्ति सः तद्दिनं समीपे आगतं, तद्दिनम् अस्ति इदानीम्। इदानीं राजा एतावता नागतवान्। सः खिन्नः जातः, तस्य इच्छायाः भङ्गः जातः अस्ति। तादृश इच्छायाः भङ्गः जातः, एवञ्च तत्र अतिथिसत्कारोऽपि न जातः इत्येवं किञ्चित् चिन्त्यताम्। यतोहि राज्ञ ईषद्वा तत्र सामान्यतः प्रजानां पालनार्थं यत्नः विधेयः। तादृशभङ्गानुरोधेन राज्ञः ईषदनिष्टं जातमिति एवं स्वीकुर्मः, प्रत्यवायः जातः। यतोहि राज्ञा पूर्वमेव तत्र योजनीयाः भवन्ति जनाः। अत्र मम अभावे कश्चिदेवम् आगच्छति चेत् अत्र धनागारात् ईषत् धनं देयम् इत्येवं किञ्चित् वक्तव्यं भवति। परन्तु तथा सः नियोजनं न कृतवान् इति कृत्वा तस्य अनिष्टं भवति इति स्वीकुर्वन्तु। तादृश अनिष्टस्य परम्परया कर्ता भवति अयं ब्राह्मणः इत्येवम्। अथवा तत्र ब्राह्मणस्य कश्चन श्रमः सञ्जातः, केचन तत्र पीडयन्तः सन्ति तम्, अतः रक्षार्थं राज्ञः समीपे आगतवान्। राजा तथा नासीत् तत्काले इत्येवं। यागः अत्र अनेन क्रियमाणः आसीत्, ब्राह्मणेन यागः क्रियमाणः आसीत्। यागे केचन बाधां कुर्वन्तः सन्ति, अतः तस्य रक्षणार्थम् अयं राज्ञः समीपे आगतवान्। राजा तावता तत्र नासीत्, अन्यस्य नियोजनमपि तेन एवम् उक्त्वा न गतमस्ति, अतः केचन तत्र साहाय्यं न कृतवन्तः। तर्हि सर्वोऽपि दोषः इदानीं राज्ञा याति, यतोहि यागादीनां परिरक्षणं राज्ञा कर्तव्यमस्ति। तत्तेन न कृतम् इति कृत्वा यत्काले राजा आयाति तत्काले यागः समाप्तः सञ्जातः, बहु पाठः कृतः अन्येन इत्येवं रीत्या राज्ञः कश्चन दोषः इत्येवम् उन्नेतुं शक्यते किल। तद्वत् पित्रा उक्तं तस्य अनुष्ठानम् अस्माभिर्न कृतम् इति कृत्वा पितरिच्छायाः भङ्गो जातः। तादृशभङ्गेन अनिष्टं किञ्चित् जातम्। अन्यस्य इच्छायाः अस्माभिर्भङ्गः कृतः किम् अस्ति, इदानीं पितृचरणानाम् इच्छा अस्ति, एवं भाव्यमित्येवं। तस्याः इच्छायाः यदि अस्माभिर्भङ्गः कृतः तर्हि पितृवाक्यत्यागः कृतः इति भवति किल। पितृवाक्यस्य त्यागः कृतः, यतोहि पितृ इच्छायाः भङ्गः कृतः। तादृशभङ्गानुरोधेन अनिष्टं जातं। पितृचरणैः अनिष्टं न कृतं किमपि, ते उक्तवन्तः एवमेवं भाव्यमिति, परन्तु पुत्रेण न श्रुतं, तद्विरुद्धत एव वर्तितं। ते किमपि अनिष्टं न कृतवन्तः, परन्तु यस्मात् पितृवाक्यस्य उल्लङ्घनं जातम्, अतः तत्र किं भविष्यति, अनिष्टं किञ्चित् भविष्यति इत्येव। पितृवाक्यस्य उल्लङ्घनं जातमिति कृत्वा अनेन पितृवाक्यपरिपालनं न कृतमस्ति इति कृत्वा तत्र अनिष्टं किञ्चित् जायते। तस्य परम्परया अयं प्रयोजकः भवति, पिता प्रयोजको भवति। यतोहि पितुः तादृशी इच्छा आसीत्, तस्याः इच्छायाः भङ्गः अनेन कृतः अस्ति इति कृत्वा अनिष्टं जातं। तर्हि परम्परया पितुः तत्र प्रयोजकत्वरूपकर्तृत्वं वक्तुं शक्यते। तद्वदत्रापि कश्चित् सन्ध्यावन्दने प्रेरयति, सः अत्यन्तम् आप्तः अस्ति, आप्त इच्छायाः अस्माभिर्भङ्गः कृतः किल, अतः अनिष्टं किञ्चित् जायते, ते च परम्परया अनिष्टकर्तारः भवन्ति इति केषाञ्चित् आधुनिकानां व्याख्यानं, परन्तु एवं सम्यक् नास्ति इति अग्रे उच्यते। तत्तु न सम्यक्। साक्षात् परम्परया वा यः स्वार्थस्य विशेष्यः
यश्च समभिव्याहृतक्रियाकारकपदार्थः तदुभयत्र स्वशब्दस्य शक्तिग्रहेण प्रकृते अनिष्टस्य कर्तुर्वा स्वभङ्गनिमित्तके इत्यत्र स्वशब्देन ग्रहणापत्तेः प्रयोजकेच्छायाः अग्रहणापत्तेश्च। तत्र सामान्यतः किं भविष्यति, अयं पक्षः न समीचीनः। किमर्थम्? इदानीं स्वशब्देन किं ग्राह्यम् इत्युच्यते। साक्षात् परम्परया वा यः स्वार्थस्य विशेष्यः, स्वार्थस्य नाम स्वपदघटितं यत् पदम्, समस्तं पदं वा किञ्चित् भवति किल, तत् तस्य यः विशेष्यः भवति, अनुयोगिनी स्वत्वम् इत्युच्यते, तत् तादृशविशेष्यः स्वार्थस्य यः विशेष्यः, नाम यत् सामान्यतः अस्माभिः परिष्कारः क्रियते, स्वपदघटितः परिष्कारः क्रियते, तत्र यः विशेष्यो भवति सः स्वपदेन ग्रहीतुं शक्यते। अथवा यश्च समभिव्याहृतक्रियाकारकपदार्थः, तत्रैव समीपे विद्यमानः यः क्रियाकारकादिपदार्थः, तदुभयत्र स्वशब्दस्य शक्तिग्रहः अस्ति। स्वघटितपदस्थले यः अत्यन्तं विशेष्यो भवति तद्वा स्वपदेन अनुयोगिनी स्वत्वम् इत्युच्यते। अथवा समभिव्याहृतक्रियाकारकपदार्थः यदि अस्ति, तादृशक्रियाकारकपदार्थबोधनं वा शक्यते कर्तुम्। तथा सति इदानीं किं वक्तव्यं भवति, प्रकृते अनिष्टस्य कर्तुर्वा स्वभङ्गनिमित्तक इत्यत्र स्वशब्देन ग्रहणापत्तेः। तैः कथम् उक्तम्? या स्वकीया इच्छा तद्भङ्गनिमित्तकं यदनिष्टं तादृश अनिष्टस्य कर्ता यः प्रवर्तक, स्वम् इच्छायाः भङ्गः तादृशभङ्गनिमित्तकं यदनिष्टं तादृश अनिष्टस्य कर्ता इत्येवं तत्र स्वभङ्गः निमित्तं यस्य अनिष्टस्य इत्येवम् उच्यते। तर्हि तत्र अनिष्टस्य स्वस्य भङ्गः स्वभङ्गः, स्वभङ्गः निमित्तं यस्य इत्येवं क्रियते। स्वस्य भङ्गः स्वभङ्गः, स्वभङ्गः निमित्तं यस्य इत्येवं स्वीक्रियते। स्वभङ्गनिमित्तकम् इति बहुव्रीहिपदं लब्धम्। तत्र बहुव्रीहेः अन्यपदार्थः विशेष्यो भवति इति कृत्वा विशेष्यं जातम् अनिष्टम् स्पष्टमस्ति। स्वभङ्गः निमित्तं यस्य इति बहुव्रीहिश्चेत् स्वभङ्गनिमित्तकम् इति पदं जातम्। स्वशब्दघटित पदमस्ति स्वभङ्गनिमित्तकम्, तत्र विशेष्यमस्ति अनिष्टम्। किमर्थम्? बहुव्रीहो अन्यपदार्थः विशेष्यो भवति। तर्हि इदानीं स्वशब्देन किं ग्राह्यम् आपद्यते? अनिष्टं ग्राह्यम् आपद्यते। अथवा द्वितीयम्, यश्च समभिव्याहृतक्रियाकारकपदार्थः, अत्र क्रियाकारकपदार्थः अस्ति, कर्ता कारकमस्ति, तर्हि स्वशब्देन कर्तुर्वा ग्रहणं स्यात्। स्वभङ्गनिमित्तक इत्यत्र अनिष्टस्य वा ग्रहणं स्यात्, स्वार्थस्य विशेष्यः। स्वभङ्गनिमित्तकम् इति बहुव्रीहेः विशेष्यः अस्ति अनिष्टं, तस्य वा ग्रहणं स्यात्। अथवा द्वितीय एतदनुरोधेन कारकरूपस्य कर्तुर्वा ग्रहणं स्यात्, परन्तु इच्छायाः ग्रहणं न स्यात्। इच्छा प्रकृते स्वार्थस्य विशेष्यः नास्ति। किमर्थम् इति चेत् स्वभङ्गनिमित्तकम् इत्यनेनैव समासः समाप्तः चेत् तादृशं यदनिष्टं, पुनः समासान्तरं, पुनः तस्य कर्ता तृतीयसमासः, तादृशकर्तुः इच्छा चतुर्थः समासः आहत्य चतुर्थसमासस्य अन्ते अस्ति इच्छा प्रविष्टा अस्ति। अत्र तु प्रथमसमासस्थले तु अनिष्टमेव बुध्यते। तर्हि तादृशस्वार्थस्य विशेषः अनिष्टं भवति, इच्छा न भवति। क्रियाकारकमिति पक्षः नीयते चेत् कर्ता भवति, इच्छायाः क्रियाकारकस्वरूपत्वं नास्ति। अतः तत्र स्वशब्देन तयोः अनिष्टस्य वा कर्तुर्वा ग्रहणं स्यात्, प्रयोजके इच्छायाः ग्रहणं कर्तुं न शक्यते। मास्तु इति वक्तुं न शक्यते, यतोहि स्वपदमिच्छापरमिति ग्रन्थकारः स्वयम् उक्तवान् इति कृत्वा एतादृशव्याख्यानं तद् शब्दमर्यादाम् उल्लङ्घ्य भवति इति कृत्वा
न युज्यते इत्येवम्। अतः एवं व्याख्येयम् इति कथं तर्हि अस्य व्याख्यानं कर्तव्यम् इत्यादि निरूपणमस्ति। इदम् अग्रिमकक्षायां पश्यामः। नमस्कारः।